असच्छत्तिष्ठ सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेश सन्नितः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्य गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरं विधियुक्तं ततः साक्षादन्तर्धानं चकारः। असच्छत्तिष्ठ सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेश सन्नितः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः।
गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्ज गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं तत साक्षादन्तर्धानं चकारः। इति दशाक्षरमन्त्रस्तोत्रं समाप्तम्। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेशसंज्ञितः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्तिसंयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधियुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्ज गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो
ब्रह्मभूतः सकथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं ततः साक्षादन्तर्धानं चकारः। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेश संयतः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधियुतं ततः सोऽहन्तर्हितोऽभव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रभुतं यथा। सर्वांस्तज्य गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः सकथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं ततः साक्षादन्तर्धानं चकारः। इति दशाक्षरमन्त्रस्तोत्रं समाप्तम्। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे
योगो गणेश सन्नितः शान्तिभ्य शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मण गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्य गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं ततः साक्षादन्तर्धानं चकारः। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेश सन्नितः शान्तिभ्य शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मण गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः।
गणेशानं परित्यज्य कर्म ज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्ज गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं ततः साक्षादन्तर्धानं चकारः। इति दशाक्षरमन्त्रस्तोत्रं समाप्तम्। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेशसंज्ञतः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्तिसंयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधियुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्म ज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्ज गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरं विधियुक्तं ततः साक्षादन्तर्धानं चकारः। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे।
संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनि सत्तमा। संयोगायोगयोर्योगे योगो गणेश संयतः शांतिभ्य शांतिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मंत्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहंतर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शांति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रभुतं यथा। सर्वांस्तज्ज गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं ततः साक्षादन्तर्धानं चकारः। इति दशाक्षरमन्त्रस्तोत्रं समाप्तम्। असच्छक्तिष्ठ सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनि सत्तमा। संयोगायोगयोर्योगे योगो गणेश संयतः शांतिभ्य शांतिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहंतर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शांति समायुक्तश्च रामे त्वत्कुतो भयः।
गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्य गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं ततः साक्षादन्तर्धानं चकारः। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेशसंज्ञितः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्तिसंयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधियुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्य गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरं विधियुक्तं ततः साक्षादन्तर्धानं चकारः।
इति दशाक्षर मंत्र स्तोत्रम समाप्तम्। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे माययाहीनो भवति मुनि सत्तमा। संयोगायोगयोर्योगे योगो गणेश संयतः शान्तिभ्य शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्य गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरं विधियुक्तं ततः साक्षादन्तर्धानं चकारः। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे माययाहीनो भवति मुनि सत्तमा। संयोगायोगयोर्योगे योगो गणेश संयतः शान्तिभ्य शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहन्तर्हितो भवः।
ततोऽहं गणराजं तं भजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्म न गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रभुतं यथा। सर्वांस्तज्ज गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं ततः साक्षादन्तर्धानं चकारः। इति दशाक्षरमन्त्रस्तोत्रं समाप्तम्। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेशसंज्ञितः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्तिसंयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधियुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तं भजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्म न गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रभुतं यथा।
सर्वांस्तज्ज गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा कृतस्तस्मै ददौ मन्त्रं दशाक्षरं विधियुक्तं ततः साक्षादन्तर्धानं चकारः। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेशसंज्ञितः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्तिसंयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधियुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्म न गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रभुतं यथा। सर्वांस्तज्ज गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा कृतस्तस्मै ददौ मन्त्रं दशाक्षरं विधियुक्तं ततः साक्षादन्तर्धानं चकारः। इति दशाक्षरमन्त्रस्तोत्रं समाप्तम्। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा।
संयोगायोगयोर्योगे योगो गणेश सन्नितः शान्तिभ्य शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मण गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्मज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्य गणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं ततः साक्षादन्तर्धानं चकारः। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेश सन्नितः शान्तिभ्य शान्तिदः प्रोक्तो भजने भक्ति संयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधीयुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मण गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः।
क्लेशानं परित्यज्य कर्म ज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्जगणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरम् विधियुक्तं तत साक्षादन्तर्धानं चकारः। इति दशाक्षरमन्त्रस्तोत्रं समाप्तम्। असच्छक्तिश्च सत्सूर्यः समो विष्णुर्महामुने अव्यक्तः शङ्करस्तेषां संयोगे गणपो भवे। संयोगे मायया युक्तो गणेशो ब्रह्मनायकः अयोगे मायया हीनो भवति मुनिसत्तमा। संयोगायोगयोर्योगे योगो गणेशसंज्ञितः शान्तिभ्यः शान्तिदः प्रोक्तो भजने भक्तिसंयुतः। एवमुक्त्वा गणेशस्य ददौ मन्त्रं समुद्गलः एकाक्षरं विधियुतं ततः सोऽहन्तर्हितो भव। ततोऽहं गणराजं तमभजं सर्वभावतः तेन शान्ति समायुक्तश्च रामे त्वत्कुतो भयः। न गणेशात् परं ब्रह्मन गणेशात् परं तपः न गणेशात् परं कर्म ज्ञानं न गणपात् परम्। न गणेशात् परो योगो भक्तिर्न गणपात् परा तस्मात् स सर्वपूज्योऽयं सर्वादौ सिद्धिदायकः। गणेशानं परित्यज्य कर्म ज्ञानादिकं चरे तत्सर्वं निष्फलं याति भस्मनि प्रहुतं यथा। सर्वांस्तज्जगणेशं यो भजते नन्यचेतसा सर्वसिद्धिं लभेत् सद्यो ब्रह्मभूतः स कथ्यते। एवमुक्त्वा त्रितस्तस्मै ददौ मन्त्रं दशाक्षरं विधियुक्तं तत्।